ओम. संस्कृत मुद्गल पुराण खंड 9 योगचरितम अध्याय 5 सार्वभौम योग. श्री गणेशाय नमः. दक्ष उवाच धन्योऽहं कृतकृत्योऽहं कृतस्त्वया महामुने येन गणेशमाहात्म्यं श्रावितं योगदायकं गणेशगीतासारादि कथितं तु विशेषतः ज्ञानं योगप्रदं पूर्णं संक्षेपेण त्वया परं तन्न बुद्धं मया सर्वमतः सौलभ्यतो वद योगं क्रमयतुं पूर्णं येन योगी नरो भवेत्. सूतोवाच एवं पृष्टो महायोगी मुद्गलस्तमवाच यत् हर्षेण महता युक्तस्ततेऽहं कथयामि तु. मुद्गलोवाच धन्योऽसि कृतकृत्योऽसि साक्षात् गणपतेः किल विभूतिवाचकस्तत्र न चित्रमिदमुत्तमं त्वया पृष्ठं महाभाग लोकोपराकारकं सर्वेषां सुलभत्वेन योगशान्तिपदप्रदं कथयामि च ते प्रीत्या गुह्यं वेदरहस्यकं शृणुष्वैकमना दक्ष योगं शान्तिप्रदायकं चित्तं पञ्चविधं प्रोक्तं तेषु पञ्चविधो रसः सरसं चित्तं हृत्सृज्य योगी भवति मानवः क्षिप्तं मूढं च विक्षिप्तमेकाग्रं च निरोधकं चित्तं पञ्चविधं विद्धि जगत्सु ब्रह्मसु स्थितं व्यष्टिभावे स्थिता ये तु जन्तवो विविधात्मकः लक्षचतुरशीतिषु योनिषु सम्भवः किल देहभोगादिमार्गेषु कुशलाः सम्भवन्ति ये तेषु स्वस्वप्रपञ्चेषु नानाकार्यपरायणाः तैः क्षिप्तं कार्यसिद्ध्यर्थं चित्तं कार्येषु नित्यदा तत्कार्यप्रकाशेन प्रकाशयति तान् हृदि तेन कार्येषु दक्षास्ते भवन्त्यत्र न संशयः तदेव क्षिप्तसंज्ञं त्वं चित्तं जानीहि मानद केचित् स्वल्पज्ञकास्तेषु केचिज्ञानाधिकामताः मध्यमाः केचिदेवं तु नानाभेदाश्रिता नराः त्रिविधेषु विभागेषु स्थिता नानाविभेदतः नानाज्ञानयुतास्तेषां रूपं न कथितुं क्षमं लक्षचतुरशीतिषु जन्तवो विविधात्मकाः व्यष्टिस्थाः सर्वकार्येषु ज्ञानहीना भवन्ति ये ते मूढाः कथत्ये लोकर्विषये चतुरैः सदा तेषु नानाविधा भेदा अल्पाधिकसुमध्यमाः तेषां प्रकाशकं चित्तं नानाभूढस्वभावगं तदेव मूढसंज्ञाख्यं चित्तं ज्ञातव्यमञ्जसा परैः सम्बोधितो जन्तुर्न बुबोधविचारतः कार्यं नानाविधं तस्य चित्तं मूढं प्रकीर्तितं व्यष्टिष्ठा ये नरा दक्ष स्वधर्मनिरताः सदा नानातपः परा भूत्वा मुक्तिमिच्छन्ति शाश्वतीं विषयेषु विरज्यैव सदा ब्रह्मपरायणाः कुर्वन्ति विविधं कर्माहर्निशं मुक्तिकारणात् तदपि ब्रह्महृदयेन दृष्टं तैर्महात्मभिः न संसारसुखे चित्तं तेषां रमति कर्हिचित्त अतो विक्षिप्तचित्तास्ते मता योगिजनैः पुरा ब्रह्मार्पणक्रियाः सर्वाः कुर्वन्त्यन्तर्बाह्यजाः विशेषेणैव क्षिप्तोऽहं संसारे मायया सदा विगतक्षेपणं सर्वे नानासाधनभावतः तेषां मुक्त्यर्थमन्त्यन्त
चित्तं प्रकाशयति भावनां चित्तं क्रियात्मिकां तेन विक्षिप्तं तत् प्रकीर्तितं तत्र नानाक्रियायाश्च सामर्थ्येन विमोहितः जानाति देवतां तुष्टां ममोपरि न संशयः कदा देवप्रसादादि गृह्यविक्षेप्तसंयुतः अनाधारां क्रियां कुर्याद्देवज्ञावशगो मुधा स्वप्नेषु विविधान् भावान् पश्यति तद्गतचेतसा सत्यं स्वप्नं मदीयं तु मान्यं तादृशजं चरेत् एवं विक्षिप्तभावेन मोहितः स कदाचन अनाधारं करोत्येव नानातपः प्रभावतः समष्टिव्यष्टिसंस्थं यच्चित्तं वैराटगं परं तेन व्यष्टिं समाव्याप्य भुङ्क्ते स विविधं सुखं वैराटस्य क्रिया प्रोक्ता व्यापिका शास्त्रसम्मते तत्र व्यापकभावस्य चित्तं प्रकाशमदं मतं तत्त्वेषु विविधेष्वेव स्थूलसूक्ष्मादिगेषु च व्यापकभावकाशत्वा चित्तं तेषु स्थितं मतं समष्टिव्यष्टिसंयोगेनं ब्रह्म स्थूलगं परं तथा स्वप्नगतं सूक्ष्मं सौक्षुप्तं समसंस्थितं चेतनाभावगं पूर्णं तद्वन्नादात्मकं मतम् अस्मिताख्यं परं ब्रह्म तेषु चित्तं प्रकीर्तितं समष्टिव्यष्टिभागस्य तयोरैक्यस्य च प्रभो प्रकाशकारकं विद्धि चित्तमेकाग्रसंज्ञितं समष्टिव्यष्टिभावेषु न भिन्नं भवतीत्यहो तेनैकाग्रं समाख्यातं चित्तं तज्ज्ञानकारकं देहश्चतुर्विधः प्रोक्तः स्थूलः सूक्ष्मः समात्मकः अस्मिताख्यश्चतुर्थश्च तेषु देही स्थितो मतः देहेषु मोहितो देही जीव इत्यभिधीयते मोहहीनः स एवापि शिवः प्रोक्तो मनीषिभिः जीवशिवात्मिका संज्ञा देहिनो भ्रममात्रतः सदैकात्मस्वभावस्त्वात् तत्र भेदो न विद्यते तत्र जीवशिवाकार भावप्रकाशकारकं चित्तमेकाग्र संज्ञाख्यं तिष्ठति देहि संश्रितं सास्मिताश्च परं चित्तमेकाग्रं विद्यते न वै देहदेहिमयं चित्तमेकाग्रं योगिनां मते चतुर्णां वपुषां यत्र ब्रह्माकारेण जायते संयोगो बिन्दुरूपं तज्ज्ञातव्यं ब्रह्म सर्वगं चतुष्पदं बुद्धैः प्रोक्तं चतुर्भिवर्जितं सदा देहानां ब्रह्मविख्यातं नानादेहस्वभावगं तत्र चतुष्पदाकार भावप्रकाशकारकं चतुर्भिवर्जितस्यैव चित्तं तिष्ठति तद्गतं देहेषु न भवेन् भिन्नं सर्वगमात्मभावतः निरोधं कथ्यते चित्तं बिन्दुधर्मप्रकाशकं जीवशिवात्मभावस्थं मोहहीनं सदात्मगं ब्रह्मसोऽहं समाख्यातं सदा भ्रान्तिविवर्जितं तत्र जीवशिवाकारमोहहीनप्रकाशकं चित्तमात्मस्वरूपस्थं निरोधं कथ्यते बुधैः देहदेहि समायोगे स्वत उत्थानमुच्यते बोधाख्यं द्वन्द्वभावेन ब्रह्मखेलकरं सदा
तत्र निरोधकं चित्तं तस्य रूपं वदाम्यहं संक्षेपेण प्रजानाथ शृणु भावसमन्वितः बाह्यं स्थूलं समाख्यात मान्तरं सूक्ष्मगम्मतं बाह्यान्तरैकभावस्थ मानन्द देहगं परं त्रिभिर्हीनं त्रयाणां च चालकं यस्मितात्मकम् अहमानुभवनैतज्ज्ञातव्ययोगिनां हृदि तेषां संयोगभावे यच्चतुर्णां वपुषां परं सर्वात्मकं भवेद्ब्रह्म पंचमं बिन्दुसंज्ञितं चतुर्विधा नरस्यैव कल्पना हृदि संस्थिता अतः परं न भेदोऽस्ति भवेद्यो नास्य कल्पना बिन्दुत्यागे निरालम्बं चित्तं भवति सर्वदा सततं तत्समाख्यातं ब्रह्मध्यातृविहीनतः न किञ्चित् ज्ञायते यत्र भेदहीनप्रभावतः सोऽहं मात्रात्मकं चित्तं निरालम्बसमाधिदम् अवलम्बनगं चित्तं चतुर्धा देहसंश्रितम् अवलम्बहीनं तद्देहिंगं चिन्मयं भवेत् परित्यागेऽधिकसंरोधनं भवेत् चित्तस्य देहदेहिभ्यां हीनत्वान्नात्र संशयः मनोवाणीविहीनं तच्चित्तं ज्ञातव्यमादरात् अस्ति नास्ति विहीनत्वादाधारधेययोगतः अवलम्बनयोगो न पंचधा योगिनां हृदि निरालम्बनकं तस्मान् मनोवाणी विवर्जितं बोधेन बुध्यते सर्वं निरालम्बं समाधिना अवलम्बनकं बोधो न विद्यते एवं बोधात्मकं ब्रह्म देहदेहि समाधिदं देहदेहि समायोगप्रकाशकं चित्तमुच्यते देहसौख्यं प्रजानाति देहि सौख्यं निरन्तरं तयोर्योगे च यत् सौख्यं जानाति ब्रह्मबोधगं पदानां बोधभावेन पदार्थानां विशेषतः उत्थानं जायते तस्मात् स्वस्थ उत्थानम् उच्यते सुखं ज्ञात्वा समुत्थानं स्वयमेव करोति यः देहदेहि च सृष्ट्वा स खेलति ब्रह्म तत्परः प्रकाशाख्यं चित्तं निरोधसंज्ञकं तिष्ठत्यत्र न संदेहो ज्ञातव्यं योगिनां हृदि बोधत्यागे समाखातं ब्रह्म साख्यं प्रजापते कः संख्या कुरुते तस्य बोधनाशप्रभावतः उत्थानवर्जितं ब्रह्म सांख्यं साक्षिस्वभावगं बोधहीनात् कदा तन्त्रोत्थानं नैव प्रजापते प्रकृतिसंभवं बोधं तयोः पुरुषसंभवं योगसौख्यं न जानाति सांख्यं बोधविहीनतः बद्ध्वा सुखं नरस्येवोत्थानं यथा प्रजापते तथा मायासुखं ज्ञात्वा ब्रह्मणोत्थानकं भवेत् तथा परत उत्थानं सांख्ये नित्यं प्रतिष्ठितं तत्र योगं प्रवक्ष्यामि येन योगी नरो भवेत् यदुत्थानसमायुक्तं भवति चेत्तद्दा भवेत् उत्थानवर्जितं दक्ष तदेवं बीजमाद्यकम् उत्थानहीनभावेन सदा सांख्यं विराजति स्वयं च उत्थानं निःसृतं तत्प्रभावतः
सांख्येन न कृतं चैत्य तथा त्युत्थानहीनतः स्वयं च स्वतः स्वत उत्थानं जायते नात्र संशयः। यदा नृतं भवेद्यक्ष तदा सत्यं प्रकीर्त्यते। एकं ब्रह्म यदा तिष्ठे सत्यं तत्केन कथ्यते। न दृष्टमनृतं येन न जानाति स सत्यकं। सदा तादृशरूपत्वादेकभावप्रदर्शनात् अत हीनत्वं धृतं तेन विशेषतः। स्वत उत्थानभावाख्यं स्वयमेवोपजायते न कृतं तेन सांख्येन स्वयमेव विनिसृतम्। अतः परत उत्थानं प्राप्तं तत्र न संशयः। संख्याहीनप्रकाख्याख्यं चित्तं तत्र प्रवर्तते। बोधहीनप्रकाशेन ज्ञायते तान्निरोधकम्। उत्थानेन युतं ब्रह्म बोधमयं प्रकीर्तितं। सांख्यमुत्थानहीनं च तयोर्योगे निजात्मकं। स्वतः परत उत्थानं तत्र नैव प्रजापते। जगतां ब्रह्मणां योगे भवति स्वस्वरूपकं। स्वस्वरूपात् परो नास्ति संयोगः तन्मयः कदा। ससमाधिः समाख्यातो ब्रह्मण्यस्यान्वयात्मकः। स्वकीयाभेदभावस्य तत्र प्रकाशकारकं। चित्तं निरोधसंज्ञं तु तिष्ठत्यत्र न संशयः। संयोगः पञ्चदादक्ष भवति शृणुरूपकं। तस्य भिन्नं प्रवक्ष्यामि लोकानां हितकारणात्। एते भेदाः समाख्याता योगेन लवतां यदुः। स्वसंवेद्येन सन्देहस्तेन सृष्टांश्च पालितः। एतेषां रूपमास्थाय खेलति स्वस्वरूपकं। नानालीलाकरं प्रोक्तं तदेवं वेदवादिभिः। उत्पत्तिनाशसंयुक्ता भेदा एते पनिषिभिः। तेषां निजस्वभावस्त्वाद् स्वानन्द उच्यते। तद्ब्रह्मशक्तिरूपाख्यं ज्ञातव्यं भेदधारणात्। तत्रासत्काशभावेन चित्तं तिष्ठति निश्चितम्। एतैर्भेदैर्विहीनं यदमृतं ब्रह्म कथ्यते। एतेषां जीवनं नित्य तच्च सत्स्वरूपकं। तद्ब्रह्म सौरमाख्यातं भेदहीनप्रभावतः। तत्र नित्यस्थ काशाख्यं चित्तं निरोधकं मतम्। असत्सत् द्विविधं प्रोक्तं तयोर्योगे समात्मकं। ससंवेद्यं परं ब्रह्म विष्णुर्द्वन्द्वप्रवेशनात्। तत्रानन्दप्रकाख्याख्यं चित्ते निरोधसंज्ञितं। तिष्ठते तेन योगीन्द्रास्तं गच्छन्ति समाधिना। त्रिभिर्हीनं त्रिभुर्युक्ताम्यव्यक्तं नेतिकारकं। मोहहीनप्रभावेण तुरीयं ब्रह्म कथ्यते। तदेव शिवसंज्ञाख्यं ज्ञातव्यं योगसेवाय। तत्र नेति प्रकाशाख्यं
चित्तं तिष्ठति तद्गतं त्रिविधं मोहसंयुक्तं मोहहीनं चतुर्थकं तेषां संयोगभावे वै स्वसंवेद्यप्रकीर्तितं पूर्णसंयोगभावाख्यं पञ्चं ब्रह्म तत्स्मृतं तस्मात् परो न संयोगः कथ्यते योगिभिः सदा स एव गणनाथस्तु स्वानन्दाख्यः प्रकीर्तितः तत्र निजप्रकाशाख्यं चित्तं तिष्ठति सर्वगम् अतः परमयोगाख्यं ब्रह्ममाया विवर्जितं तदेव योगिभिः प्रोक्तं निवृत्तिसुखदायकं न तत्र जगतां दक्ष ब्रह्मणां योग उच्यते तस्यापि तेषु यद्वच्च तेनायोगे इति स्मृतः ब्रह्मणि तन्मयभावनेन स्वस्वसंयोग उच्यते तस्मान्निवृत्तिरापन्ना तेन निवृत्तिसंज्ञकम् स्वसंवेद्यस्य नाशेन लभ्यते यसमाधिना नागतं न गतं ब्रह्म संयोगः कुत्र जायते तत्रायोगप्रकाशाख्यं चित्तं निरोधसंज्ञितं तिष्ठति चापवादेषु निवृत्तिसुखदायकम् इदं पञ्चविधं चित्तं कथितं ते प्रजापते जगत्सु ब्रह्मसु तज्ञं नानाप्रकाशदायकं भूमयः पञ्च विख्याताश्चित्तस्य विविधात्मनः भूमीनां त्यागभावे तच्चित्तं ब्रह्ममयं भवेत् अतः पञ्चविधं चित्तं त्यजत्वं योगसेवया योगी भविष्यसि दक्षचिन्तामणि न संशयः संयोगायोगसंज्ञस्थं निरोधाख्यं मतं बुधैः अतः परो निरोधो न विद्यते न विद्यते सर्वसम्मते सार्वभौमात्मधर्मेण योगी भवति मानवः तत्र शान्ति लभे चित्तं त्यक्त्वा भूमिभवं भ्रमं योगरूपे सुखं यद्वै योगिनां हृदि वर्तते तदेव कथितुं दक्ष शक्यते च कदाचन मनोवाणीमयं चित्तं चतुर्विधं प्रकीर्तितं मनोवाणीविहीनं तु निरोधसंज्ञकं मतम् अतो योगः समाख्यातो मनोवाणीमयो न च मनोवाणीविहीनोऽपि कथ्यते नैव योगिभिः कीदृशं ब्रह्म तत्राहं योगेन कीदृशेन च ब्रह्मभूतः स्वयं जातो एभ्यः शान्तिलभेन्नरः योगे योगिनरो जातस्तत्र न जायते कदा ब्रह्म वा साधनं किञ्चित् ब्रह्मभूतस्य कारकं तन्मयत्वं ब्रह्मणि न च तन्मयवर्जनम् अतः शान्तिसमागुह्य शान्तियोगपरोऽभवत् पञ्चविधेषु चित्तेषु दृश्यते जगतां परं ब्रह्मणामैश्वरं सौख्यं रसं तत्र न धारयेत् नानारसविहीनं तु चित्तं कृत्वा प्रजापते तत्त्यक्त्वा स भवेद्योगी शान्त्या साधिमवाप्नुयात् स्तोत्रसौर्णवसनं
नन्दाग्धच्छम्य प्रेरितान्यपि प्रारब्धेन तथा कामान् भुनक्ति योगी सत्तमः। नानाद्वन्द्वविहारेषु समभावपरायणः योगी भवति शान्त्या च सदा योगसुखे रतः। ओम तत्सत् इति श्रीमदान्ते पुराणोपनिषदि श्रीमन्मौद्गले महापुराणे नवमे खण्डे योगचरिते मुद्गलदक्षसंवादे योगामृतार्थशास्त्रे चित्तभूतिनिरोधेन सार्वभौमयोगो नाम पंचमोऽध्यायः। इति योगगीतासु उपनिषत्सु सुगमासु प्रथमोऽध्यायः।